Now we will learn the shloka. Hare Krishna. We are learning Prahlada Stuti from Srimad Bhagavatam, 7th canto, 9th chapter. माताजी थोड़ा सा ऊपर करना. आई एम सॉरी, ऊपर नहीं, नीचे नीचे. अभी दिख रहा है? हाँ. This is the 10th shloka, no? यस प्रभु जी. हाँ. विप्रात विप्रात द्विसद्गुणयुतात् द्विसद्गुणयुतात् अरविन्दनाभ अरविन्दनाभ पाद अरविन्द विमुखात् स्वपचम इट इज स्वपचम वरिष्ठम मन्ये तत् अर्पित मनः वचन ईहित अर्थ प्राणम पुनाति सह कुलम न तु भूरि मनाह I'm sorry, Bhurimanaha. Translation: if a Brahmana has all the 12 of the Brahminical qualifications as they are stated in the book called Sanat Sujata, but he is not a devotee and is averse to the lotus feet of the Lord, he is certainly lower than a devotee who is a dog eater, but who has dedicated everything, mind, words, activities, wealth, and life to the Supreme Lord. Such a devotee is better than such a Brahmana because the devotee can purify his whole family, whereas the so-called Brahmana in a position of false prestige cannot purify even himself. Let us learn the shloka. विप्राद्विषद्गुणयुतात् अरविन्दनाभ. Each line we will do in the prose mode also twice, क्योंकि शब्द थोड़ा difficult है. विप्राद्विषद्गुणयुतात् अरविन्दनाभ. पादारविन्द विमुखात् स्वपचम वरिष्ठम. पादारविन्द विमुखात् स्वपचम वरिष्ठम. मन्ये तत् अर्पितमनो वचने हितार्थ. जहाँ जहाँ बड़ा शब्द है, टफ लग रहा है, थोड़ा धीरे से पढ़ के अच्छी तरह से दोहराओ. मन्ये तत् अर्पितमनो वचने हितार्थ. प्राणं पुनाति सकुलं न तु भूरिमानः. प्राणं पुनाति सकुलं न तु भूरिमानः.
दो लाइन विप्राद्विषद्गुणयुतात् अरविन्दनाभ आधारविन्द विमुखात् स्वपचं वरिष्ठम् विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् विप्राद्विषद्गुणयुतात् अरविन्दनाभ वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः पूरा श्लोक विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः One more time. विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखाश्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः अभी ट्यून में सीखेंगे लाइन बाय लाइन विप्राद्विषद्गुणयुतात् अरविन्दनाभ विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखाश्वपचं वरिष्ठम् पादारविन्द विमुखाश्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः दो लाइन विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम्
विप्राद्विषद्गुणयुतात् पादारविन्दविमुखात् शुभचं वरिष्ठं द्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् श्वपचं वरिष्ठम् पादारविन्दविमुखात् शुभचं वरिष्ठं मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः पूरा श्लोक विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् श्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः One more time. विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् श्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः Text 11. Individual words पहला सीखेंगे न एव आत्मनः प्रभुः अयं निजलाभपूर्णः मानं जनात् अविदुषः करुणः वृणीते यत् यत् जनः भगवते विदधीत मानं तच्च आत्मने प्रतिमुखस्य यथा मुखश्रीः ट्रांसलेशन देखेंगे The Supreme Lord, the Supreme Personality of Godhead, is always fully satisfied in himself. Therefore, when something is offered to him, the offering by the Lord's mercy is for the benefit of the devotee, for the Lord does not need service from anyone. To give an example, if one's face is decorated, the reflection of one's face in a mirror
is also seen to be decorated. Let us learn the shloka line by line. Naivatmana Prabhurayam Nijalabha Purnaha. Naivatmana Prabhurayam Nijalabha Purnaha. Manam Janad Avidusha Karuno Vrinite. Manam Janada Though Vidushaha is there, we are not stopping. Therefore, we will say Vidusha only. Okay. Manam Janad Avidusha Karuno Vrinite. Manam Janad Avidusha Karuno Vrinite. Yadyaj Jano Bhagavate Vidadhitamanam. Yajano Bhagavate Vidadhitamanam. Yadyajjano Bhagavate Vidadhitamanam. Yajano Bhagavate Vidadhitamanam. Tachatmane Pratimukhasya Yatha Mukashrihi. Tachatmane Pratimukhasya Yatha Mukashrihi. Tachatmane Pratimukhasya Yatha Mukashrihi. Tachatmane Pratimukhasya Yatha Mukashrihi. दो लाइन. नैवात्मन प्रभुरयं निजलाभ पूर्णः मानं जनाद अविदुष करुणो वृणीते. नैवात्मना प्रभुरयं निजलाभ पूर्णः जनाद वृणीते. नैवात्मन प्रभुरयं निजलाभ पूर्णः मानं जनाद अविदुष करुणो वृणीते. नैवात्मना प्रभुरयं निजलाभ पूर्णः जनाद अविदुष करुणो वृणीते. यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. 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 पूरा श्लोक. नैवात्मन प्रभुरयं निजलाभ पूर्णः मानं जनाद अविदुष करुणो वृणीते. यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. नैवात्मना प्रभुरयं निजलाभ पूर्णः जनाद करुणो वृणीते. यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. One more time. नैवात्मन प्रभुरयं निजलाभ पूर्णः मानं जनाद अविदुष करुणो वृणीते. यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः.
नैवात्मप्रभुरयं प्रभुरयं निजलाभपूर्णः निजलाभपूर्णः मानं मानं जनान् जनान् अविदुषः करुणो अविदुषः वृणीते करुणो यत् वृणीते यत् यत् जनो यत् जनो भगवते भगवते विदधीतमानं विदधीतमानं तच्चात्मने तच्चात्मने प्रतिमुखस्या प्रतिमुखस्य यथा यथा मुखश्रीः। मुखश्रीः। Let us complete in the tune also. It will take another 5 minutes. There is no class after this. नैवात्मनः प्रभुरयं निजलाभपूर्णः नैवात्मनः प्रभुरयं नैवात्मप्रभुरयं निजलाभपूर्णः नैवात्मनः प्रभुरयं निजलाभपूर्णः नैवात्मप्रभुरयं निजलाभपूर्णः मानं जनात् अविदुषः करुणो वृणीते मानं जनादविदुषः करुणो वृणीते मानं जनात् अविदुषः करुणो वृणीते मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् यद्यज्जनो भगवते विदधीतमानं यद्यज्जनो भगवते विदधीतमानम् यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने प्रतिमुखस्य मुखश्रीः। दो लाइन नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनाद् अविदुषः करुणो वृणीते नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनादविदुषः करुणो वृणीते नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनादविदुषः करुणो वृणीते नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः यद्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः। पूरा श्लोक नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनात् अविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनादविदुषः करुणो वृणीते यद्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः। One more time. नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनात् अविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः
नैवात्मनः प्रभुरयं मानञ्जनामदविदुषकरुणो वृणीते यद्यज्जनो भगवति विदधीतमानम् यच्चात्मने प्रतिमुखश्रीः. I will revise the shlokas learned today, 10 and 11. All of you listen attentively. Shloka 10. Vipradvishadgunayutat aravindanabha padaravindabimukat swapacham varishyam manye tadarpita manovachane hitartha pranam punati sakulam natu bhurimanaha. Verse 11. नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनात् अविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. All of you repeat after me. Hare Krishna, Krishna Krishna, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Hare Rama, Rama Rama,